पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। मध्ये कुछ किंचित अंतरायम अंतरायम अभवत् खलु अस्ति। विद्युत् नास्ति मम गृहे नास्ति। अत्र तत्र अटति वा भगिनी? अत्र तत्र अटति वा? भ्रमणं करोति वा? अटति भ्रमणं करोति करोति। सिग्नल् नास्ति वा? पुनः वदतु। अत्र इत्र अटति वा? अटति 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 किं भगिनी सिग्नल् नास्ति वा? अस्तु सिग्नल् नास्ति वा? అవగతి అయింది అంట ఏంటన్నారు? అభవత్ అభవత్ अद्य कक्ष्याः लास्ट डे अन्तिमदिनम् अस्ति खलु। परश्वः तः वयं वयं न मिलामः। चिन्तयित्वा मम दुःखम् आगति दुःखम् आगच्छति। मम दूरवाण्यां सम्भाषणं कुर्मः श्वः आरभ्य चरवाणस्य संख्या अहं गणे अस्ति खलु। सर्वान् तत् दूरवाणी संख्या इसकोनी जयलक्ष्मी महोदयी वाट्सप् समूहे अस्ति। वाट्सप् गणमध्ये अस्ति खलु। तत् संख्या गृहीत्वा वयं सम्भाषणं कुर्मः। दूरवाणीमाध्यमेन संस्कृत सम्भाषणं कुर्मः। किं करोमि? गणमध्ये आगच्छतु मल्लीश्वरी महोदये। मल्लीश्वरी भगिनी, आनंद कुमार महोदय
महोदयं पृच्छतु। पृच्छति पृच्छामि पृच्छामि एकवारं पृच्छामि पृच्छसि वा एकवारं पृच्छसि वा आहा गणमध्ये वाट्सप् गणमध्ये अहं नास्ति कोऽपि गणं मम समीपे नास्ति आहा किं करोमि महोदय कस्य संख्या नमस्कारः महोदय सर्वेभ्यो नमस्कारः सर्वे नमस्कारः नमस्कारः महोदय मम నమస్కారం మహోదయ मम प्रार्थनाय अहं प्रार्थनां सर्वेभ्यो नमस्कारः प्रप्रथमम् अहं प्रार्थनां करोमि तदनन्तरं कुशल सम्भाषणं कुर्मः अस्तु नमस्कारं महोदय। नमस्कारः